ॐ अथ षष्ठोऽध्यायः। कुमारा ऊचुः अथ ते सम्प्रवक्ष्यामः सप्ताहश्रवणे विधिं सहायैर्वसुभिश्चैव प्राप्यः साध्यो विधिस्मृतः दैवज्ञं तु समाहूय मुहूर्तं प्रक्षयत्नतः विवाहे यादृशं वित्तं तादृशं परिकल्पयेत् नभस्य आश्विनोर्जौ च मार्गशीर्षः शुचिर्नभः एते मासाः कथारम्भे श्रोतॄणां मोक्षसूचकाः मासानां विप्रहेयानि तानि त्याज्यानि सर्वथा सहायासेतरे तत्र कर्तव्यः सोद्यमास्ये देशे देशे तथा सेयं वार्त्या प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनाः स्त्रियः शूद्रादयो ये च तेषां बोधो यतो भवेत् देशे देशे विरक्ता ये वैष्णवाः कीर्तनोत्सुकाः तेष्वेव पत्रप्रेष्यं च तल्लेखनमितीरितं सतां समाजो भविता सप्तरात्रं सुदुर्लभः अपूर्वरसरूपैव कथा चात्र भविष्यति श्रीभागवतपीयूषपानाय रसलम्पटाः भवन्तस्य तदा शीघ्रम् आयात प्रेम तत्पराः नावकाशः कदाचिन्ने दिनमात्रं तथापि तु सर्वथा आगमनं कार्यं क्षणोऽत्रैव सुदुर्लभः एवं कारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत् तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलं शोधनं मार्जनं भूमेर्लेपनं धातुमण्डनं ग्रहोपस्करमुद्धृत्य गृहकोणे निवेशयेत् अर्वाकपंचाहतो यत्नाद् आस्तीर्णानि प्रमेलयेत् कर्तव्यो मण्डपः प्रोक्तैः कदलीखण्डमण्डितः फलपुष्पदलैर्विस्वक्वितानेन विराजितः चतुर्दिक्षु ध्वजारोपो बहुसम्पदि विराजिता ऊर्ध्वं सप्तैव लोकास्य कल्पनीया सविस्तरं तेषु विप्राविरक्तास्य स्थापनीया प्रबोध्य च पूर्वां तेषाम् आसनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तथा दिव्यम् आसनं परिकल्पयेत् उद्मुखो भवेद् भक्ता श्रोता वै प्राङ्मुखस्तथा प्रामुखस्येद्भवेद्वक्ता श्रोता चोद्मुखस्तथा अथवा पूर्वदिग्गेया पूज्यपूजकमध्यतः श्रोतॄणामागमे प्रोक्ता देशकालादिको विरक्तो वैष्णवो विप्रो वेदशास्त्रविशुद्धिकृत् दृष्टान्तकुशलो धीरो वक्ता कार्यो अतिनिःस्पृहः अनेकधर्मविभ्रान्ता स्त्रीणा पाखण्डवादिनः सुखशास्त्रकथोच्चारैत्याज्यास्ते यतिपण्डिताः वक्तुः पार्श्वे सहायार्थम् अन्ये स्थाप्यस्तथाविधा पण्डितः संशयक्षेतः लोकबोधनतत्परः वक्त्रा क्षौरं प्रकर्तव्यं दिनादवाक्व्रताप्तये अरुणोदयसौ निर्वृत्य शौचं स्नानं समाचरेत् नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः कथा विघ्नविघाताय गणनाथं प्रपूजयेत् पितॄन् सन्तर्पशुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्ततः कृष्णम् उद्दिश्य मन्त्रेण चरेत् पूजाविधिं क्रमात् प्रदक्षिणं नमस्कारान् पूजान्ते स्तुतिमाचरेत् संसारसागरे मग्नं दीनं मा करुणानिधे कर्ममोहगृहीताङ्गं मामुद्धरभवार्णवात् श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता
ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत्। स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलं तदा। श्रीमद्भागवता आख्योऽहं प्रत्यक्षा कृष्ण एव हि स्वीकृतो वसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफला सर्वथा त्वया। निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव। एवं दीनवचः प्रोवाच वक्तारं चाथ पूजयेत्। शम्भुस्य वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत्। सुखरूप प्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय। तदग्रे नियमः पश्चात् कर्तव्या श्रेयसे मुदा। सप्तरात्रं यथाशक्त्या धारणीयः स एव हि। वर्णं पञ्चविप्राणां कथाभङ्गनिवृत्तये। कर्तव्यः तैर्हरिर्जाप्यं द्वादशाक्षरविद्यया। ब्राह्मणान् वैष्णवांश्चान्यान् तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्याज्ञा स्वयम् आसनमाविशेत्। लोकवित्तधनागारं पुत्रचिन्तां विदुष्य च कथाचिता शुद्धमती सा लभेत फलमुत्तमम्। आसूर्योदयामारभ्य शास्त्रत्रयप्रहरान्तकं वाचनीया कथा सम्यग् धीरकण्ठं सुधीमता। कथाविरामः कर्तव्यो मध्याह्ने घटिकाद्वयं। तत्कथामनुकार्यं वै कीर्तनं वैष्णवैस्तथा। मलमूत्रजयार्थमिलघ्वाहारः सुखावः हविष्यान्नेन कर्तव्यो ह्येकवारं कथार्थिना। उपोष्य सप्तरात्रं वै शक्तिश्चेत् शृणुयात् तथा। कृतपानं पयःपानं कृत्वा वै शृणुयात् सुखम्। फलाहारेण वा भाव्यम् एकभुक्तं वा पुनः। सुखसाध्यं भवेद्यत्तु कर्तव्यं श्रवणाय तत्। भोजनं तुं वरं मन्ये कथाश्रवणकारकं। नोपवासे वरः प्रोक्तं कथा विघ्नकरो यदि। सप्ताहावृत्तिना पुंसां नियमा शृणु नारद। विष्णुदीक्षाविहीनानां नाधिकारा कथाश्रवे। ब्रह्मचर्यम् अदासुक्ति पत्रवाल्यां च भोजनं। कथासमाप्तौ भुक्तिं च कुर्यान्न नित्यं कथावृत्ति। द्विदलं मधुतैलं च गरिष्ठान्नं तथैव च। वादुष्टं परियुतं जह्या नित्यं कथावृत्ति। कामं क्रोधं मदं मानं मत्सरं लोभमेव च। दम्भं मोहं तथा द्वेषं दूरे च कथावृत्ति। कथावृत्ति वेद वैष्णव विप्राणां गुरुगोवृत्तीनां तथा। स्त्रीराजमहतां निन्द्यां वर्जयेद्या कथावृत्ति। रजस्वला अन्त्यज्य म्लेच्छ पतित व्रात्यैस्तथा। दृढवेदवाह्यस्य न वदेद्या कथावृत्ति। सत्यं शौचं दया मौनमार्जवं विनयं तथा। उदारमानसं तद्वदेवं कुर्यात् कथावृत्ति। दरिद्रस्य क्षयरोगी निर्भाग्या पापकर्मवान् अनपेत्यो मोक्षकामा शृणुयाच्च कथामिमाम्। अपुष्पा काकवन्ध्या च वन्ध्या या च आर्भका। श्रद्गर्भा चया नारी तया श्राव्या प्रयत्नता। एतेषु विधिना श्राव्ये तदक्षरतरं भवेत्। अति उत्तमा कथा दिव्या कोटियज्ञफलप्रदा। एवं कृत्वा व्रतविधिमुद्यानं यथाचरेत् जन्माष्टमी। व्रतविधं कर्तव्यं फलकाञ्चभिः। अकिञ्चनेषु भक्तेषु प्रायो नोद्यमापग्रहः। श्रवणेनैव पूतास्ते निष्कामा वैष्णवा यथा। एवं नगाः यज्ञे अस्मिन् समाप्ते श्रोतृभिस्तथा। पुस्तकस्तु तु भक्तुस्य पूजा कार्याति भक्तितः। प्रसाद तुलसीमाला श्रोतृभ्यास्यति यतां। मृदङ्गताललितं कर्तव्यं कीर्तनं तथा। जयशब्दं नमःशब्दं शङ्खशब्दं च कारयेत्। विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च दीयतां। विरक्तश्चेद् भवेत् श्रोता गीतावाच्या परेयनि। गृहस्येदथा होमः कर्तव्यः कर्मशान्तये।
प्रतिश्लोकं तु जुह्याधीन् द्विधादय समस्य च पायसं मधुसर्पिष्य तिलानादिकसंयुतम् अथवा हवनं कुर्यात् आयत्रासु समाहितात् तन्मयत्वयात् पूर्णस्य परमस्य च तत्त्वतः होमासक्तो बुधो होम्यं दत्यात् फलसिद्धये नानाच्छिद्रनिरोधार्थं न्यूनता अधिकतानयोः दोषयोः प्रशमार्थं च पठ्येन्नाम सहस्रकं तेन स्यात् फलं सर्वनास्त्यस्मादधिकं यथा द्वादश ब्राह्मणान् पश्चात् भोजयेन मधुपायसै दद्यात् स्वर्णं धेनुं च व्रतपूर्णत्वहेतवे सक्तो फलत्रयमितं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्य लिखितं ललिताक्षरं सम्पूज्य आवाहनाद्यैस्तदुपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यै पूजिताय तात्मने आचार्याय सुधीर दत्त्वा मुक्त्या स्याद्भवबन्धने एवं कृते विज्ञाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यान् संशया कुमारा ऊचु इति ते कथितं सर्वं किं भूया श्रोतुमिच्छसि श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिता श्रोतुवाच इति युक्ता ते महात्माना प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनां शृण्वतां सर्वभूतानां साप्ताहं नियतात्मनां यथाविधि ततो देवं तष्टुः पुरुषोत्तमं तदन्ते ज्ञानवैराग्यं भक्तीनां पुष्टता परा तारुण्यं परमं चाभूत सर्वभूतमनोहरं नारदस्य कृतार्थो भूतिसिद्धे स्वयमनोरथे पुलकीकृतशरमाङ्गा परमानन्दसंवृता एवं कथां समाकर्ण्य नारदो भगवत्प्रिया प्रेम गद्गदया वाचा तानुवाच कृताञ्जलिः धन्योऽस्मि अनुगृहीतो अस्मि भवद्भिः करुणापरे अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्ये तवोपोधना वैकुण्ठस्थो यतः कृष्णश्रवणाद्यस्य लभ्यते सोऽतुवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमः परिभ्रमन् समायाता सुखो योगेश्वरस्तदा तत्राययौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमा कथावसाने निजलाभपूर्णा प्रेम्णा पठन् भागवतं शनैः शनैः द्रष्टा सदस्या परमोरुतेजसं सद्या समुद्धाय दुर्महासनं सद्या समुत्थाय ददुर्महासनं प्रीत्या सुरर्षितं पूजयत् सुखं स्थितोऽवदत् संशृणुतामलां गिरं श्रीशुकुवाच निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः धर्मः प्रोजितकैतवो अत्र परमो निर्मत्सरणां सतां वेद्ये वास्तवमत्र वस्तुं शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरा सद्यो हृद्यवरुध्यते यत्र कृतिभिः शुश्रूषुस्तत्क्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् पारमहंसमेवममलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यम् आविष्कृतं तच्छृण्वन् प्रपठन् विचारण परो भक्त्या विमुचेन्नरा स्वर्गे सत्ये च कैलासे वैकुण्ठे नात्ययं रसः अतः पिबन्तुं सद्भाग्या मामुञ्चत कहेर्षिता सूतुवाच एवं ब्रुवाणे सति बादरायणो मध्ये सभायां हरिराविरासीत् प्रह्लादबलि
उद्भवफाल्गुनादिभिर्वृतः सुरर्षिस्तमपूजयंस तान् दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनमग्रतस्तदा भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय प्रह्लादस्तालधारी तरलगतितया चोद्भवाकांसधारी वीणाधारी सुरर्षि स्वरकुशलतया रागकर्तार्जुनोऽभूत् इन्द्रेवादीन् मृदङ्गं जय जय शुक्राः कीर्तयन्ति ते कुमारः यत्रागे भावभक्त्या सरसरचनया व्यासपुत्रो बभूव ननर्थमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत्सु तेजसाम् अलौकिकं कीर्तनमदेदीक्ष्य हरिप्रसन्नोऽपि वचो ब्रवीत् मत्तो वरं भावव्रतात् प्रणिद्धुं प्रीता कथा कीर्तनतोऽस्मि साम्प्रतम् श्रुत्वेति तद्वाक्यमति प्रसन्नाः प्रेमार्द्रचित्ता हरिमुच्चरेते नगाः गाथासु च सर्वभक्ते एभिस्त्वया भाव्यमितं प्रयत्नतात् मनोरथोऽयं परिपूर्णीयः तथेति चोक्त्वान्तर्धीयताच्युता ततो अनमच्चरणेषु नारदः तथा सुखादीनपि तापसांस अथ पृष्टा परिनष्टमोहा सर्वे ययोपीतकथामृतास्ते भक्तिः सुताभ्यां सह रक्षिता सा शास्त्रे स्वकीयेऽपि तदा सुखेन अतो हरिर्भागवतस्य सेवना चित्तं समाधाति वैष्णवानां दारिद्र्यदुःखजरदाहितानां मायापिशाची परिमर्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जति सौनकुवाच सुखेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरर्षयो तदा ब्राह्मसिन्धिं मे संशयं त्वमिं सूतुवाच आकृष्णनिर्गमात् 30 वर्षाधिकगते कलौ नवमीतो नभस्ये च कथारम्भं सुकोऽकरोत् परीक्षिन् श्रवणान्ते च कलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजो अकथयत् कथां तस्मादपि कलौ प्राप्ते 30 वर्षगते सति उचुरुर्जे सिते पक्षे नवम्यां ब्राह्मणसुता इत्यस्तत्ते समख्यातं यत् पृष्टो वन्यत्वया नघ कलौ भागवती वर्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्तेति हेतुमिमं भक्तविलासकारिणी सन्ता कथानकविदं पिबदादरेण लोके तीर्थपरिशीलनसेवया किं स्वपुरुषमपि वीक्ष्य पाशहस्तं वदति यमाकिरतस्य कर्णमूले परिहर भगवत्कथासु प्रमान् प्रभुरहम् अन्यनृणां च वैष्णवानाम् असारे संसारे विषयविषसङ्गाकुलधियाचरणार्थं क्षेमार्थं पिबत सुखगाथा तुलसुधां किमर्थं व्यर्थं भो व्रजत कुपथे कुत्सित कथे परीक्षित साची यश्रवणगतम् इत्युक्ति कथने
सप्रभा संस्थेन श्रीसुखे निरिता कथा कंठे संभतेन स वैकुंठर प्रभुर्भवेत् इति च परमं गुह्यं सर्वसिद्धान्तसिद्धं सपदि निहितं शास्त्रपुञ्जं विलोच्य जगति सुखकथातो निर्मलं नास्ति किञ्चिदपि विपरसुखहेतुर्द्वादशस्कन्धसारम् एतां यो नियतया शृणोति भक्त्या यस्यैनं कथयति सुधवैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते याथात्यर्यान् हि भुवने किमप्यसाध्यम् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये श्रवणविधिकथनं नाम षष्ठोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। श्रीमद्भागवत महात्म्यम् श्रीमद्भागवतं नाम पुराणं लोकविश्रुतं शृणुया श्रुत्या युक्तो मम सन्तोषकारणं नित्यं भागवतं यस्तु पुराणं पठते नरः प्रत्यक्षरं भवेत् तस्य कपिलादानजं फलं। श्लोकार्थं श्लोकपादं नित्यं भागवतोद्भवं पठते शृणुयात् यस्तु गोसहस्रफलं लभेत् यः पठेत् प्रयतो नित्यं श्लोकं भागवतं सुता अष्टादश पुराणानां फलमाप्नोति मानवः नित्यं मम कथा यत्र तत्र तिष्ठन्ति वैष्णवाः कलिवाया नरास्ते वै ये अर्चयन्ति सदा मम वैष्णवानां तु शास्त्राणि ये अर्चयन्ति गृहे नराः सर्वपापविनिर्मुक्ता भवन्ति सुखबन्धिता ये अर्चयन्ति गृहे नित्यं शास्त्रं भागवतं कलौ आस्फोटयन्ति वल्गन्ति तेषां प्रीतो भवाम्यहम् यावद्दिनानि हे पुत्र शास्त्रं भागवतं गृहे तावत् पिबन्ति पितरः क्षीरं सर्पिर्मधुदकं यक्षन्ति वैष्णवे भक्त्या शास्त्रं भागवते ये कल्पकोटिसहस्राणि मम लोके वसन्ति ते ये अर्चन्ति सदा गेहशास्त्रं भागवतं नरः पीडितान् तथैव विविधा यावदाभूतसम्प्लवम् श्लोकार्थं श्लोकपादं वा परं भागवतं गृहे सततो वत्सहस्रेषु किमन्यः शास्त्रसङ्ग्रही न यस्य तिष्ठते शास्त्रं गृहे भागवतं कलौ न तस्य पुनरावृत्तिं यां विपासात् कदाचन कथं सा वैष्णवो गेव शास्त्रं भागवतं कलौ गृहे न तिष्ठते यस्य स्वपशादधिको हि सा सर्वस्वलेनापि लोके सा कर्तव्या शास्त्रसङ्ग्रहा वैष्णवस्तु सदा भक्त्या तुष्टर्थकं मम पुत्रक यत्र यत्र भवेत् पुण्यं शास्त्रं भागवतं कलौ तत्र तत्र सदैवाहं भवापि त्रिदिशैषः तत्र सर्वाणि तीर्थानि नदी नदसरांसि च यज्ञाः सप्तपुरी नित्यं पुण्यं सर्वशिलोच्छया श्रोतव्यं मम शास्त्रं हि यशो धर्मजयार्थिना पापक्षयार्थं लोकेस्य मोक्षार्थं धर्मबुद्धिना श्रीमद्भागवतं पुण्यमारोग्य पुष्टिमुत्तमं पठनात् श्रवणाद्वापि सर्वपापै प्रमुच्यते। श्रीमद्भागवतं पुण्यम् आयुमारोग्यमुपदिष्टं पठनात् श्रवणाद्वापि सर्वपापै प्रमुच्यते न शृण्वन्ति न हृष्यन्ति श्रीमद्भागवतं परं सत्यं सत्यं हि लोके स तेषां स्वामी सदा यमः न गच्छन्ति यदा मृक्ता श्रोतुं भागवतं सुता एकादश्यां विशेषेण नास्ति पापरतस्तथा श्लोकं भागवतं चापि श्लोकार्धं पादमेव वा लिखितं तिष्ठते यस्य गृहे तस्य वसाम्यहं सर्वाश्रमाभिगमनं सर्वतीर्थावगाहनं न तथा पावनं निर्णां श्रीमद्भागवतं तथा यत्र यत्र चतुर्वक्त्र श्रीमद्भागवतं भवेत् गच्छामि तत्र तत्राहं गौर्यथा सुतवत्सला मत्कथावाचकं नित्यं मत्कथाश्रवणे रतं मत्कथाप्रीतमनसं नाहं तक्ष्यामि तं नरं श्रीमद्भागवतं पुण्यं दृष्ट्वा नोदिष्टिते यः संवात्सरं तस्य पुण्यं विलयं याति पुत्रक। श्रीमद्भागवतं दृष्ट्वा
प्रत्युत्थानाभिवादनैः सम्मानयेत तं दृष्ट्वा भवेत् कीर्तिमातुला दृष्टा भागवतं दूरात् विक्रमेत सुखं हि यः पदे पदे यस्वमेधस्य फलं प्राप्नोत् संशयम् उत्थाय प्रणमेत यो वै श्रीमद्भागवतं नरं तन्पुत्रान् तथा दारान् भक्तिं च प्रत्यदाम्यहम् महाराजोपचारैस्तु श्रीमद्भागवतं सुतशृण्वन्ति ये नरा भक्त्या तेषां वश्यो भवाम्यहम् ममोत्सर्वेषु सर्वेषु श्रीमद्भागवतं परं शृण्वन्ति ये नरा भक्त्या मम प्रीत्यै च सुव्रत वस्त्र अलङ्करणैः पुष्पैर्धूपदीपोपकारकैः वशीकृतो हृदयं तैश्च सत्स्त्रियः सत्पतिर्यथा। ओम श्री परमात्मने नमः। वृंदावन बिहारी लाल जी की जय।